अष्टमस्कन्धः अथ पञ्चमोऽध्यायः। फिफ्त् चाप्टर्। श्रीशुक उवाच राजन्नुदितमेतत्ते हरे कर्माघनाशनं गजेन्द्रमोक्षणं पुण्यं रैवतं तु अन्तरं शृणु। पञ्चमो रैवतो नाम मनुस्ताम् अससोदरः बलिविन्द्यादयस्तस्य सुता अर्जुनपूर्वकाः विभुरिन्द्रस्सुरगणा राजन्भूतरयादयः हिरण्यरोमा वेदशिरा ऊर्ध्वबाह्वादयो द्विजाः पत्नी विकुण्ठा शुभ्रस्य वैकुण्ठैः सुरसत्तमैः तयोस्वकलया जज्ञे वैकुण्ठो भगवान् स्वयं वैकुण्ठकल्पितो येन लोको लोकनमस्कृतः रमया प्रार्थ्यमानेन देव्या तत्प्रियकाम्यया तस्यानुभावकथितः गुणाश्च परमोदयाः भौमान् रेणून् सविममे यो विष्णोर्वर्णयेद्गुणान् षष्ठस्य चक्षुषः पुत्रः चाक्षुषो नाम वै मनुः पूरुषसुद्युम्न प्रमुखाश्चाक्षुषात्मजाः इन्द्रः मन्त्रद्रुमस्तत्र देवा आप्यादयो गणाः मुनयः तत्र वैराजन् हविष्मद्वीरकादयः तत्रापि देवः सम्भूत्यां वैराजस्याभवत्सुतः अजितः नाम भगवान् अंशेन जगतः पतिः पयोधिं येन निर्मत्य सुराणां साधिता सुधा भ्रममाणोऽम्बसि धृतः कूर्मरूपेण मन्दरः राज उवाच यथा भगवता ब्रह्मन् मथितः क्षीरसागरः यदर्थं वा यतश्चाद्रिं ददाराम्बुचरात्मना यथामृतं सुरैः प्राप्तं किञ्चान्यत् अभवत्ततः एतद्भगवतः कर्म वदस्व परमाद्भुतं त्वया सङ्कथ्यमानेन महिम्ना सात्वतां पतेः नातितृप्यति मे चित्तं सुचिरं तापतापितं सूत उवाच सम्पृष्टो भगवानेवं द्वैपायनसुतो द्विजाः अभिनन्द्य हरेर्वीर्यम् अभ्याचष्टुं प्रचक्रमे श्रीशुक उवाच यदा युद्धे सुरैर्देवा बाध्यमानाशितायुधैः गतासवो निपतिता न उत्तिष्ठेरन् स्म भूयशः यदा दुर्वाससशापात् स इन्द्रालोकास्त्रयो नृप निःश्रीकाश्चाभवन् तत्र नेषुरिज्यादयः क्रियाः निशाम्यैतत्सुरगणा महेन्द्रवरुणादयः नाद्यगच्छन् स्वयं मन्त्रैः मन्त्रयन्तो विनिश्चयं ततो ब्रह्मसभां जग्मुः मेरोर्मूर्धनि सर्वशः सर्वं विज्ञापयाञ्चक्रुः प्रणताः परमेष्टिने सविलोक्य इन्द्रवायुवादीन् निस्सत्त्वान् विगतप्रभान् लोकानमङ्गलः प्रायान् असुरान् यथा विभुः समाहितेन मनसा संस्मरन् पुरुषं परम् उवाच उत्फुल्लवदनः देवान् स भगवान् परः अहं भवो यूयमथोऽसुरादयो मनुष्यतिर्यद्रुमघर्मजातयः यस्यावतारां शकला विसर्जिता व्रजाम सर्वे शरणं तमव्ययं न यस्य वध्यो न च रक्षणीयो न उपेक्षणीयादरणीयपक्षः अतापि सर्गस्थितिसंयमार्थं धत्ते रजः सत्त्वतमांसि काले अयं च तस्य स्थितिपालनक्षणः सत्त्वं जुषानस्य भवाय देहिनां
तस्माद् व्रजामः शरणं जगद्गुरुं स्वानां स नो धास्यति शंसुरः प्रियः। श्रीशुक उवाच इत्याभाष्यसुरान्विधाः सह देवैररिन्दम अचितस्य पदं साक्षात् जगामतमसः परं तत्रादृष्टस्वरूपाय श्रुतपूर्वाय वै विभो स्तुतिमब्रूत दैवीभिः गीर्भिस्तु अवहितेन्द्रियः। ब्रह्म उवाच अविक्रियं सत्यमनन्तमाद्यं गुहाशयं निष्कलमप्रतर्क्यं मनोग्रयानं वचसा निरुक्तं नमामहे देववरं वरेण्यं विपश्चितं प्राणमनोधियात्मनाम् अर्थेन्द्रियाभासमनिद्रमव्रणं छायातपौ यत्र न गृध्रपक्षौ तमक्षरं कं त्रियुगं व्रजामहे। अजस्य चक्रं तु अजयेर्यमानं मनोमयं पञ्चदशारमाशु तृणाभिविद्युच्चलमष्टनेमि यदक्षमाहुस्तमृतं प्रपद्ये य एकवर्णं तमसः परं तत् अलोकमव्यक्तमनन्तपारम् आसाञ्चकारोपसुपर्णमेनम् उपासते योगरथेन धीराः न यस्य कश्चातिति तर्तिमायां यया मनो मुह्यति वेदनार्थं तं निर्जितात्मात्मगुणं परेशं नमाम भूतेषु समं चरन्तम् इमे वयं यत्प्रिययैव तन्वा सत्त्वेन सृष्टा बहिरन्तराविः गतिं न सूक्ष्मां ऋषयश्च विद्महे कुतोऽसुराद्या इतरः प्रधानाः पादो महीयं स्वकृतैव यस्य चतुर्विधो यत्र हि भूतसर्गः स वै महापुरुष आत्मतन्त्रः प्रसीदतां ब्रह्म महाविभूतिः अम्बस्तु यद्रेत उदारवीर्यं सिद्ध्यन्ति जीवन्त्युत वर्धमानाः लोकास्त्रयोथाखिललोकपालाः प्रसीदतां ब्रह्म महाविभूतिः सोमं मनो यस्य समामनन्ति दिवोकसां वै बलमन्धवा आयुः ईशो नगाना प्रजनः प्रजानां प्रसीदतां नः स महाविभूतिः अग्निर्मुखं यस्य तु जातवेदा जातक्रियाकाण्डनिमित्तजन्मा अन्तः समुद्रेणु पचन् स्वधातून् प्रसीदतां नः स महाविभूतिः यच्चक्षुरासीतरनिर्देवयानं त्रयीमयो ब्रह्मण एष दिष्ट्यं द्वारं च मुक्तेरमृतं च मृत्युः प्रसीदतां नः स महाविभूतिः प्राणादभूत्यस्य चराचराणां प्राणः सहो बलमोजश्च वायुः अन्वास्पसम्राजमिवानुगावयं प्रसीदतां नः स महाविभूतिः श्रोत्रादिशो यस्य हृदश्च खानि प्रजक्किरेखं पुरुषस्य नाभ्याः प्राणेन्द्रियात्मासु शरीरकेतं प्रसीदतां नः स महाविभूतिः बलान् महेन्द्रः त्रिदशाः प्रसादान् मन्योर्गिरीशो दिशनाद्विरिञ्चः खेभ्यश्च छन्दांसि ऋषयो मेढतक्कः प्रसीदतां नः स महाविभूतिः श्रीर्वक्षसः पितरश्छाययासन् धर्मस्तनादितरः पृष्ठतो भूत् द्यौर्यस्य शीष्णोऽप्सरसो विहारात् प्रसीदतां नः स महाविभूतिः विप्रो मुखं ब्रह्म च यस्य गुह्यं राजन्य आसीत् भुजयोर्बलं च ऊर्वोर्विडोजोङ्घ्रिरवेदशूद्रौ प्रसीदतां नः स महाविभूतिः लोभोदरात् प्रीतिरुपर्यभूद्युतिः यस्तः पशव्यस्पर्शेन कामः भ्रुवोर्यमक्पक्ष्मभवस्तु कालः प्रसीदतां नः स महाविभूतिः
द्रव्यं वयः कर्मगुणान् विशेषं यद्योगमाया विहितान् वदन्ति यद्दुर्विभाव्यं प्रबुधापवादं प्रसीदतां नः स महाविभूतिः नमोऽस्तु सस्मा उपशान्तशक्तये स्वाराजलाभप्रतिपूरितात्मने गुणेषु मायारचितेषु वृत्तिभिः न सज्जमानाय नमः स्वदूतये सत्वं नो दर्शयात्मानम् अस्मत्करणगोचरं प्रपन्नानां दिदृक्षूणां सस्मितं ते मुखाम्बुजं तैस्तैः स्वेच्छाधृतैरूपैः काले काले स्वयं विभो कर्म दुर्विषहं यन्नः भगवान् तत्करोति हि क्लेशभुर्यल्पसाराणि कर्माणि विफलानि वा देहिनां विषयार्थानां न तथैवार्पितं त्वयि नावमकर्मकल्पोऽपि विफलाय ईश्वरार्पितः कल्पते पुरुषस्यैष स हि आत्मा दयितो हितः यथा हि स्कन्दशाखानां तरोर्मूलावसेचनम् एवम् आराधनं विष्णोः सर्वेषाम् आत्मनश्च हि नमस्तुभ्यम् अनन्ताय दुर्वितर्क्यात्मकर्मणे निर्गुणाय गुणेशाय सत्वस्थाय च साम्प्रतम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने पञ्चमोऽध्यायः। श्री हरये नमः, श्री हरये नमः, श्री हरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।